प्रमथानां सृष्टिः इत्येवं प्रार्थितः शम्भुः इत्येवं प्रार्थितः शम्भुः ब्रह्मणा विश्वयोनिना ब्रह्मणा विश्वयोनिना ससर्जात्मसमप्रख्यान् सर्वगान् सर्वशक्तिकान् प्रबोध परमानन्दा परिवाहित मानसान् प्रमथान् विश्वनिर्माण प्रलयापादनक्षमान् सृष्टप्रमथवर्गेषु वर्णाश्रमपरिक्रमान् अप्राकृतसदाचारान् उपादिशदथ प्रभुः तेषु प्रमथवर्गेषु सृष्टेषु परमात्मना रेणुकोदारुकश्चेति द्वावभूतां शिवप्रियौ सर्वविद्याविशेषज्ञौ सर्वकार्यविचक्षणौ मायामलविनिर्मुक्तौ महिमातिशयोज्वलौ आत्मानन्द परिस्फूर्ति रसास्वादनलम्पटौ शिवतत्त्वपरिज्ञाना तिरस्कृतभवामयौ नानापथमहाशैव तन्त्रनिर्वाहतत्परौ वेदान्तसारसर्वस्व विवेचनविचक्षणौ नित्यसिद्धौ निरातङ्कौ निरङ्कुशपराक्रमौ तादृशौ तौ महाभागौ संवीक्ष परमेश्वरः समर्थौ सर्वकार्येषु विश्वासपरमाश्रितौ अन्तःपुरद्वारपालौ
गणेश्वरौ रेणुकदारुकावुभौ गणेश्वरौ रेणुकदारुकावुभौ विश्वासभूतौ नवचन्द्रमौलेः विश्वासभूतौ नवचन्द्रमौलेः अन्तःपुरद्वारगतौ सदातौ अन्तःपुरद्वारगतौ सदातौ वितेनतुर्विश्वपतेस्तु सेवाम् वितेनतुर्विश्वपतेस्तु सेवाम् इति प्रमथानां सृष्टिः ॐ तत्सदिति ॐ तत्सदिति श्रीशिवगीतेषु श्रीशिवगीतेषु सिद्धान्तागमेषु सिद्धान्तागमेषु शिवाद्वैतविद्यायां शिवाद्वैतविद्यायां शिवयोगशास्त्रे शिवयोगशास्त्रे श्रीरेणुकागस्त्य संवादे श्रीरेणुकागस्त्य संवादे श्रीवीरशैव धर्मनिर्णये श्रीवीरशैव धर्मनिर्णये श्रीशिवयोगि शिवाचार्य विरचिते श्रीशिवयोगि शिवाचार्य विरचिते श्रीसिद्धान्तशिखामणौ श्रीसिद्धान्तशिखामणौ जगत्सृष्टिविचारो नाम जगत्सृष्टिविचारो नाम द्वितीयः परिच्छेदः द्वितीयः परिच्छेदः